जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 18 श्लोक नंबर 1। अथ 18 सर्गः। तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपम् विचिन्वतश्च वैदेहीं किञ्चिच्छेषा निशाभवत्। षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांस विरात्रे ब्रह्मरक्षसाम्। अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबोध्यत महाबाहुर्दशग्रीवो महाबलः। विबुध्यतु महाभागो राक्षसेन्द्रः प्रतापवान् स्रस्तमाल्यम्बरधरो वैदेहीमन्वचिन्तयत्। भृशं नियुक्तस्तस्याञ्च मदनेन मदोत्कटः न तु तं राक्षसः कामम् शशाकात्मनि गूहितुम्। स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां तां नगैर्विविधैर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मत्तैश्च विहगैर्विचित्रां परमाद्भुतैः। ईहामृगैश्च विविधैर्वृतां दृष्टिमनोहरैः वीथिः सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणां नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम् अशोकवणिकामेव प्राविशत् सन्ततद्रुमाम्। अङ्गनाशतमात्रन्तु तं व्रजन्तमनुव्रजन् महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः। दीपिकाः काञ्चनिः काश्चित् जगृहुस्तत्र योषितः बालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैश्चैव भृङ्गारैर्जह्रुः सलिलमग्रतः मण्डलाग्राभृसीश्चैव गृह्यान्यः पृष्ठतो ययुः। काचिद्रत्नमयीं पात्रीं पूर्णां पानस्य भ्राजतीं दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ। निद्रामदपरीताक्ष्यो रावणस्योत्तमस्त्रियः अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव। व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः समाल्याकुलमूर्धजाः। प्रयान्तं नैऋतपतिं नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रियभार्यास्तमन्वयुः। स च कामपराधीनः पतिस्तासां महाबलः सीतासक्तमना मन्दो मन्दाञ्चितगतिर्बभौ। ततः काञ्चीनिनादञ्च नूपुराणाञ्च निस्वनं शुश्राव परमस्त्रीणां कपिर्मारुतनन्दनः। तञ्चाप्रतिमकर्माणमचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं
ददर्श हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादवभासितम् गन्धतैलावसिक्ताभिर्ह्रियमाणाभिरग्रतः कामदर्पमदेर्युक्तम् जिह्मताम्रायते क्षणम् समक्षमिव कन्दर्पमपविद्धशरासनम् मथितामृतफेनाभमरजो वस्त्रमुत्तमम् सपुष्पमवकर्षन्तम् विमुक्तं सक्तमङ्गदे तं पत्रविटपेलीनः पत्रपुष्पशतावृतः समीपमुपसङ्क्रान्तम् विज्ञातुमुपचक्रमे अवेक्षमाणस्तु तदा ददर्श कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः तन्मृगद्विजसङ्घुष्टम् प्रविष्टः प्रमदावनम् क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः कृतः परमनारीभिः ताराभिरिव चन्द्रमाः तं ददर्श महातेजास्तेजोवन्तं महाकपिः रावणोऽयं महाबाहोरिति सञ्चिन्त्य वानरः सोऽयमेव पुरा शेते पुरमध्ये गृहोत्तमे अवप्लुतो महातेजा हनूमान् मारुतात्मजः स तथाप्युग्रतेजाः स निर्धूतस्तस्य तेजसा पत्रे गुह्यान्तरे सक्तो मतिमान् संवृतोऽभवत् स तामसितकेशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गीमुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 18 सर्गः। जानकीकान्तस्मरणम्। जय जय राम राम।